इयम् आकाशवाणी देहली वर्तते। संस्कृतसौरभम् इति कार्यक्रमे तत्र भवतां भवतीनां च स्वागतम्। अहम् अस्मि डॉक्टर ब्रिजमोहनः। अद्य साक्षात्कारवार्तायां विषयो वर्तते संस्कृते आधुनिकतावादः। मया सह अत्र समुपस्थिताः सन्ति वाग्देवी समुपासकाः, परमवैदिकाः, सुप्रसिद्ध ज्योतिर्विज्ञाः, वेदादि विभिन्न शास्त्र निष्णाताः, नवदेहलीस्थस्य श्रीलाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य ज्योतिष विभागस्य सहायकाचार्य डॉक्टर खेमराज रेग्मी महोदयाः। महोदयाः, भवतां कार्यक्रमे अस्मिन् हार्दिकं स्वागतम्, अभिवन्दनम्, अभिनन्दनं च। धन्यवादाः आचार्याः। सुविदितम् एतत् समेषामपि शेमुषीमतां यत् भारतीया संस्कृति न अधिगन्तुं पार्यते संस्कृतज्ञानम् अन्तरा। संस्कृतिम् अन्तरेण निर्जीवं जीवनं जीविनः संस्कृतिः हि स्वान्तस्य संस्कर्त्री, सद्भावनानां भावयित्री, धैर्यस्य धारयित्री, दमस्य दात्री, सदाचारस्य सञ्चारयित्री, आत्मावबोधस्य अवगमयित्री, सुखस्य साधयित्री, शान्तेः सन्धात्री च काश्चित् अनुत्तमा शक्तिः। सा इयं संस्कृतिः अजस्रं रक्षणीया, पालनीया, परिवर्धनीया इति भारतीय संस्कृतेः समुद्धाराय अवबोधाय च संस्कृतज्ञानम् अनिवार्यम्। आचार्यः, अतः वयं सर्वादौ ज्ञातुम् इच्छामः किं नाम संस्कृतं वैदिकसाहित्ये, तस्य किं स्वरूपम्? धन्यवादाः आचार्याः। भवद्भिः अत्यन्तः रमणीयः प्रश्नः पृष्टः। यः प्रश्नः इदानीम् अत्यन्तः प्रासङ्गिको वर्तते। संस्कृतं नाम दैवीवाक् अन्वाख्याता महर्षिभिः। संस्कृतभाषा भारतस्य अमूल्यनिधिः अस्ति। अनादिकालतः अस्माकं देशस्य राष्ट्रीयजीवने तस्याः अपरिमितप्रभावो विद्यते। समस्तम् अपि भारतीयं साहित्यं संस्कृतजातं च तस्यां पूर्णतया अनुप्रामाणितम् अस्ति। संस्कृतं नाम ज्ञानविज्ञानं, सत्यं, नित्यं, सनातनं, सार्वकालिकं, सार्वभौमिकं, सार्वदेशिकं च अस्ति। अतः चत्वारो वेदाः, षड् अङ्गानि, षड् दर्शनानि, 18 पुराणानि, महाभारतं, रामायणम् एतेषां शास्त्राणां ग्रन्थानां वा भाषा संस्कृतम् अस्ति। संस्कृतं नाम भारतस्य प्रतिष्ठा, गौरवञ्च। आचार्यो वदति भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा, अर्थात् भारतस्य द्वे प्रतिष्ठे स्तः, संस्कृतं संस्कृतिश्च। अतः वयं वक्तुं शक्नुमः संस्कृतस्य भारतस्य वा चिन्तनं नाम वसुधैव कुटुम्बकम्। लोकाः समस्ताः सुखिनो भवन्तु, सत्यं वद, धर्मं चर, अतिथिदेवो भव, मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव। एतादृशस्य ज्ञानविज्ञानस्य चिन्तनं च यत्र सन्निहितं तन्नाम संस्कृतमिति। बहुशोभनं भवद्भिः उक्तम् आचार्याः। समग्रमपि पुरातनं भारतीयं वाङ्मयं संस्कृतम् आश्रित्य एव अवतिष्ठते इति सुविदितं। न केवलं भारतीय संस्कृति संरक्षणार्थम् एव आवश्यकं संस्कृतम्, अपि तु संस्कृतम् एतत् विविध संस्कृति प्रसार साधनं, भारतीय भाषाणाम् अभिवृद्धि हेतु, राष्ट्रभाषायाः समुन्नतेः साधकम्, आर्यभाषायाः गौरवस्य प्राणभूतम्। अधुना वयं ज्ञातुम् इच्छामः यत् संस्कृतभाषायां का आधुनिकता वर्तते इति ब्रुवन्तु। यद्वयम् आधुनिकतायां सम्प्रति स्मः, अधुना भवम् इति आधुनिकं। संस्कृतवाङ्मये शास्त्रेषु वा यः कोऽपि आदेशः उपदेशः वा अस्ति
सः नित्यः सनातनः सार्वकालिकः सार्वभौमिकः सार्वदेशिको विद्यते। यथा महर्षि पतञ्जलिना योगदर्शने योगाङ्गानि कथितानि। अहिंसा, सत्यम, अस्तेय, ब्रह्मचर्य, अपरिग्रह एते यमाः नियमाः। शौच, संतोष, तपस्वाध्याये सुरप्रणिधानानि नियमाः। शौचः, संतोषः, तपः, स्वाध्यायः, ईश्वरशरणागतिः एते नियमाः। पूर्वोक्त विषयाः सार्वकालिकाः, सार्वदेशिकाः, सार्वभौमिकाः, आधुनिकाश्च सन्ति। तथापि शास्त्रेषु शिथिलता सरलता अपि दृश्यते। एतदपि आधुनिकतायाः परिणाम एव। शास्त्रेषु आदौ सूत्राणि भवन्ति, अर्थात् साररूपः भवति। शनैः शनैः तेषां वृत्तिः टीका तट्टिकारूपेण परिणमतां परिवर्ततां विस्तारम् आधुनिकतां च भजते। यथा आचार्यपाणिनिना सूत्राणि, महर्षि कात्यायनेन वार्तिकानि, महर्षि पतञ्जलिना महाभाष्यं, पश्चात् व्याख्याः टीकादयः लिखिताः। धर्मशास्त्रग्रन्थेषु अष्टविवाहानां वर्णनं प्राप्यते। ब्राह्मो दैवस्तथा वार्षः, प्राजापत्यस्तथासुरः, गान्धर्वो राक्षसश्चैव, पैशाचाश्चाष्टमो धमः। पश्यन्तु भवन्तः, तत्र प्राचीनतायाः अपि अन्वेषणं स्यात्। किमर्थम् इत्युक्ते न हि पतितं विना, न हि पुरातनतां विना आधुनिकता अग्रे सरति, अथवा आधुनिकतायाः मूला भित्तिः प्राचीनतायामेव वर्तते। संस्कृतवाङ्मये आधुनिकतायाः विषये यद् भवद्भिः पृष्टं, यदत्र जिज्ञासितं, तत्र एवं कथयितुं शक्यते। आधुनिकता अर्थात् सृष्टिप्रक्रियापरकं, सृष्टिप्रक्रिया शब्देन यतद् अस्माभिः अवश्यमेव ज्ञातुं शक्यते। नाम काचित् नवीना सर्जना अथवा सर्जनायाः या प्रक्रिया या परंपरा। वस्तुतः अत्र प्रश्नः उदेति, किमु असतः सद्भावः अभावस्य भाव आयाति, अथवा कश्चन पूर्वस्य पूर्वस्थितस्य उत्पत्तिः भवति इति प्रथमा जिज्ञासा। यदि आधुनिकं विज्ञानम् अनुसरामः, डाल्टन महोदय वदति यद् आणविक सिद्धान्तः आटमिक एनर्जी इति अनुसारेण पदार्थस्य नाशः न कदापि भवति। पदार्थस्य अनन्तता अनादिता सिद्धा भवति। पुनः गतिशीलता गतिहीनता यो उत्थानं पतनं सर्जनं संहार इति भवन्ति। अतः एतादृशस्थले जगतः वा आंशिक निर्माणम् आंशिक ध्वंसः संभवतः। इतः स्पष्टं भवति यत् कस्यचन नवीनस्य सर्जना न भवति, अवश्यं तस्य पुरातनं सत्ता भवति, तस्मात् तस्य विस्तारः भवति। एतत् प्रमाणीकुरुते अस्माकं श्रीमद्भगवद्गीता। श्रीमद्भगवद्गीता एतद् वदति, नासतो विद्यते भावो नाभावो विद्यते सतः, अर्थात् असतः भाव न भवति, अर्थात् पूर्वः यः नास्ति तस्य पश्चात् उत्पत्ति न भवति। अपि च यः वर्तते सम्प्रति, यद् वस्तु सम्प्रति वर्तते तस्य परस्तात् कदापि अभावः नास्ति। एतेन इदं प्रतीयते यत् कस्यचन नवीना सर्जना नैव भवति, अपितु पुरातनस्य कस्यचन वस्तुनः सत्तामात्रेण विद्यमानत्वात् तस्याः सत्तायाः परिवर्तनं परिमणनं परस्मात् भवति। एतस्यैव प्रमाणीकरोति सांख्यदर्शनस्य सत्कार्यवादः। असदकरणात् उपादानग्रहणात् सर्वसंभवाभावात् शक्तस्य शक्यकरणात् कारणभावात् च सत्कार्यम्। अस्यैव पुष्टिं करोति आर्षग्रन्थः सूर्यसिद्धान्तः। शास्त्रमाद्यं तदेवेदं यत्पूर्वं प्रभाभास्कर युगानां परिवर्तेन कालभेदेऽत्र केवलः। आधुनिक विषये महाकवि कालिदासः स्वमतम् उपस्थापयति। आधुनिकवादे पुराणमित्येव न साधु सर्वं, न चापि काव्यं नवमित्तवद्यं, सन्तः परीक्षान्त्यरन्तं भजन्ते मूढः परप्रत्ययनेन बुद्धि। संस्कृतं सार्वभौमिकं सार्वदेशिकं सार्वकालिकं च वर्तते।
इदं भवद्भिः बहुशोभनम् उक्तम्। संस्कृतवाङ्मये निहितज्ञानस्य अस्मिन् आधुनिके युगे सामान्यजनेभ्यः कथं ज्ञानं भवेत् इति उदाहरणेन स्पष्टं कुर्वन्तु महोदय। भारतीय चिंतन परंपरायां सर्वेषां शास्त्राणाम् आधारा वेदा सर्वविदितं वर्तते। सर्वाः सद्विद्याः वेदेभ्य एव निःसृताः सन्ति। यथा सृष्टिविज्ञानं, भौतिकविज्ञानं, वृष्टिविज्ञानं, शास्त्रशस्त्रविज्ञानं, वनस्पतिविज्ञानादयः इति। सम्प्रत्य अनुसन्धानमाध्यमेन यत् ज्ञानं भवति तत्सर्वं न्यूनाधिकरूपेण वेदेषु उपलभ्यते। सर्वेपि विद्वज्जनाः भारतीयदार्शनिकाः, आचार्यशिक्षकप्रवराः, स्मृतिकाराः, सर्वतत्त्वमीमांसदक्षाः, वैयाकरणाः, अन्ये च आचार्याः, शास्त्रकाराः वेदानां परमं प्रामाणिकत्वं प्रतिपदम् उद्घोषयन्ति। न केवलं भारतीया अपितु पाश्चात्यापि वेदानां ज्ञानमूलत्वं निर्वादरूपेण स्वीकुर्वन्ति। वेदेषु निहितज्ञानस्य सम्यक् ज्ञानार्थं वेदाङ्गानि प्रवृत्तानि सन्ति। अहम् अत्र वेदाङ्ग अन्तर्गत ज्योतिषशास्त्रे वनस्पतिविज्ञानस्य चर्चां कर्तुम् इच्छामि। अद्यतनजीवविज्ञाने वनस्पतिषु पादपेषु च यत् श्वसनं, जननं, परिवर्तनं, मुकुलनं, पल्लपनं, नवीनीकरणं, पोषणं, रोगनिवारणम् इत्यस्य विचारः क्रियते तत् समग्रम् आचार्यबर्हामीरेण स्वकीयायां बाराही संहितायां वनस्पति विज्ञानस्य आयुर्वेद इति नाम्ना सविस्तरेण उल्लेखः कृतः। न केवलं वनस्पतिशास्त्रस्य अपितु रसायनविज्ञानस्य, ऋतुविज्ञानस्य, जलविज्ञानस्य, मनोविज्ञानस्य, वास्तुविद्यायाः, रत्नविद्यायाः, भूगोलविद्यायाः च अत्र उल्लेखः कृतः। एतादृशज्ञानविज्ञानस्य चर्चा नैकैः आचार्यैः नैकेषु ग्रन्थेषु प्रतिपादिता। एतदेव शास्त्रेषु आधुनिकं चिन्तनं। वृक्षाणां संरक्षणसंवर्धनयोः प्रमुखम् उद्देश्यम् एतदेव यदि वृक्षाः स्वस्थाः अभविष्यन् तदा अस्माकं वनस्पत्याधारितं जीवनमपि नैरोग्यम् अभविष्यत्। सुस्थिराः वृक्षाः अस्मभ्यं शुद्धसमीरस्य संभावकाः, निर्मलनीरस्य दायकाः तथा च परिपुष्टपञ्चाङ्गं प्रदाय जीवनं रक्षिष्यति। एतादृशस्य ज्ञानविज्ञानस्य चिन्तनम् अस्माकं संस्कृतवाङ्मये सार्वकालिकं, सार्वभौमिकं, सार्वदेशिकम्, आधुनिकं च विद्यते। धन्यवादाः आचार्याः। आचार्यः भवद्भिः सम्यक्तया संस्कृतभाषायाः आधुनिकता स्पष्टीकृता। इदानीं भवद्भिः संस्कृतसौरभकार्यक्रमः श्रवणः कृतः। विषयः आसीत् संस्कृते आधुनिकतावादः। अस्माभिः सार्धं सन्ति डॉक्टर खेमराज रेग्मी महोदयाः, तैः सह डॉक्टर बृजमोहनः। एतेन सार्धं कार्यक्रमः सम्पन्नः जातः। धन्यवादः। नमो नमः।